वंदे मातरम सर्वे नमो नम अहम प्रणम्य भट्ट सोमनाथ संस्कृत विश्वविद्यालय द्वारा आयो संस्कृत आयोजता संस्कृतकथाकथनस्पर्ध अहम् अहम गोवर्धनोदार वाला सर्वे कृपया शुण्वंतो वसुदेवसुतं देवं कंसचाणूरमर्दनं देवके परमानन्दं कृष्णं वन्दे जगद्गुरुम् अस्माकं प्रियः श्रीकृष्णः बाल्ये वृन्दावने खलु आसीत् तत्र एकदा नन्दगोपः वृन्दावनवासिनश्च इन्द्रयागस्य सिद्धतां कुर्वन्ति स्म तस्मिन् समये बालः श्रीकृष्णः इन्द्रपूजायाः किं फलं कश्चन उद्देशः इति अपृच्छत् इन्द्रः प्रसन्नः भवति चेत् सः काले वृष्टिं कारयति समृद्धिश्च भवति इति पितानन्दगोपः अवदत् तदा कृष्णः गोपालकानाम् अस्माकं गोवर्धनपर्वतस्य आराधनं समुचितं कर्म इति प्रतिपादितवान् सर्वे कृष्णस्य वचनानुसारं गोवर्धनगिरिं समपूजयन् एतत् इन्द्रः सहते किं स्वस्य अवगणनात् क्रुद्धः इन्द्रः नन्दगोकुलं पीडयितुं सांवर्तकनामकान् का मेघान् आज्ञापयत् आकाशे विद्युत् स्म मेघाः गर्जन्ति स्म अतिशयवर्षधारया जलप्लवेन च भूमिरावृता अभवत्

गोवर्धनस्य आश्रये सर्वे ग्रामजनाः पशवश्च रक्षिताः एवं सप्ताह अतीतः एतद् अतिविस्मितस्य इन्द्रस्य गर्वभङ्गः अभवत् इन्द्रः क्षमस्व हे गोविन्द इति गोवर्धनगिरिधरं श्रीकृष्णं प्रार्थितवान् तदनन्तरं मेघाः निवृत्ताः आकाशः शुभ्रः अभवत् आदित्यः उदितः वृन्दावननन्दगोकुलजनाः आनन्दिताः अभवन् गोगिरिवनानां महत्त्वं ज्ञात्वा जनाः अधुनापि गोवर्धनपूजां कार्तिकशुक्लप्रतिपत्थितौ आचरन्ति गोवर्धनधराधारा गोकुलत्राणकारका विष्णुबाहो कृतोच्छ्राय कवाङ्कोटिप्रदो भव इति प्रार्थयन्ति कथायाः नीतिरेवम् अस्ति यत् गोवंशगिरिवनादीनां निसर्गनिधीनां रक्षणम् अस्माकं धर्मः रक्षितः धर्मः अस्मा रक्षति धर्मपालकः दयामयो देवश्च अति धर्मो रक्षति रक्षि श्रीकृष्णार्पणमस्तु धन्यवादः